ओम श्रीलक्ष्मीनारायणाभ्यां नमः। अथ श्रीलक्ष्मीनारायण कवचम्। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोका पितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्चावलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तेस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। अथ विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम् ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णु समन्ततः रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभो श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातो देवो लक्ष्मी जनार्दनः नारायणा बाहुमे पातो लक्ष्मी गदाग्रधः नमः पार्श्वौ सदा पातो लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातो वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातो कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः ह्रीं ह्रीं ऐं ऐं पातो पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातो नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातो श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातो कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो टं ठं डं ढं कटिं पातो नारायणनायकः तं थं दं धं पातो चोरो नमो लक्ष्मी जगत्पतेः पं फं बं भं पातो जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातो जङ्घे ह्रसौ लक्ष्मी गदाधरः सं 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 हं पातो गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत् लं छः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात् डं एं लं नाम मम मे पातो लक्ष्मी सह सकलं वभो इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो यमो मां दक्षिणे पातो नैऋत्यां निरतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत् उत्तरे धनदः पाया दैशान्यामीश्वरोऽवतो वज्रशक्तिदण्डखड्गा पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च मां दशदिच्छो सदा पातो लक्ष्मीनारायणः प्रभो प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः शङ्करश्रणोर्धरात्रेभ्यात् प्रभातेभ्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वकसेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो ॐ रणराजा चौररिपुधः पायश्च मां केशवः ह्रीं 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 ह्रसौ हसर्षौ वह्नेर्वातान् माधवः ह्रीं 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 जलपर्वताग्नि भयदः पायादनन्तो विभो
श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मी धवा पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः पराचीन पदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः गन्धाष्टकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत् धारयेद् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासो कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा च याङ्गना सा वन्देयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपाम् वर्णलक्षा पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोका पितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्ते स्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः अथ विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे अथ कवचम् ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णुः समन्ततः रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभो श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातो देवो लक्ष्मी जनार्दनः नारायणा बाहुमे पातो लक्ष्मी गदाग्रधः नमः पार्श्वौ सदा पातो लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातो वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातो कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः ह्रीं ह्रीं ऐं ऐं पातो पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातो नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातो श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातो कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो टं ठं डं ढं कटिं पातो नारायणनायकः
तं थां दं धां पातो चोरो नमो लक्ष्मी जगत्पतेः पं फां बं भां पातो जानो ॐ ह्रीं लक्ष्मी चतुर्भुजा यं रां लं वं पातो जङ्घे ह्सौ लक्ष्मी गदाधरः सं सां सं हं पातो गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत् लं छः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात् डं ऐं लं नां मं मे पातो लक्ष्मी सह सकलं वभो इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो यमो मां दक्षिणे पातो नैऋत्यां निरतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत् उत्तरे धनदः पायादैशान्यामीश्वरोऽवतो वज्रशक्ति दण्डखड्गा पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च मां दशदिक्षो सदा पातो लक्ष्मीनारायणः प्रभो प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः शङ्करशरणोर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो ॐ ॐ ॐ रणराजा चौररिपुधः पायश्च मां केशवः ह्रीं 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 ह्रा ह्रा ह्सौः ह्सौः वह्नेर्वातान् माधवः ह्रीं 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 जलपर्वताग्नि भयदः पायादनन्तो विभो श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मी धवा पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः पराचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः गन्धाष्टकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत् धारेत् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासो कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा चयाङ्गना सा वन्ध्येयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपां वर्णलक्षा पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोका पितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्चावलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमा
रमाबीजं पराशक्तेस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। अथ विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवर्षिः इत्युष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम् ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णुः समन्ततः रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभो श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कण्ठं सदा पातो देवो लक्ष्मी जनार्दनः नारायणा बाहुमे पातो लक्ष्मी गदाग्रधः नमः पार्श्वौ सदा पातो लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातो वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातो कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः ह्रीं ह्रीं ऐं ऐं पातो पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातो नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातो श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातो कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो टं ठं डं ढं कटिं पातो नारायणनायकः तं थं दं धं पातो चोरो नमो लक्ष्मी जगत्पतेः पं फं बं भं पातो जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रां लं वं पातो जङ्घे ह्रसौ लक्ष्मी गदाधरः सं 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 हं पादो गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत् लं छः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात् डं ऐं लं नां मं मे पातो लक्ष्मी सहसकलं वभो इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो यमो मां दक्षिणे पातो नैऋत्यां निरतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत् उत्तरे धनदः पाया दैशान्यामीश्वरोऽवतो वज्रशक्ति दण्डखड्गा पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च मां दशदिक्षो सदा पातो लक्ष्मीनारायणः प्रभो प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः शङ्करशरणोर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वकसेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो ॐ ॐ ॐ रणराजा चौररिपुधः पायश्च मां केशवः ह्रीं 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 ह्रा ह्रा ह्रसौः हसहसौ वह्नेर्वातान् माधवः ह्रीं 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 जलपर्वताग्नि भयदः पायादनन्तो विभो श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मी धवा पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः पराचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः गन्धाष्टिकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत् धारयेत् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृह
देहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा च याङ्गना सा वन्देयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपां वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोका पितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्चावलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्ते स्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः अथ विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानं पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे अथ कवचम् ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णु समन्ततः रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभो श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातो देवो लक्ष्मी जनार्दनः नारायणा बाहुमे पातो लक्ष्मी गदाग्रधः नमः पार्श्वौ सदा पातो लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातो वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातो कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः ह्रीं ह्रीं ऐं ऐं पातो पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातो नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातो श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातो कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो टं ठं डं ढं कटिं पातो नारायणनायकः तं थं दं धं पातो चोरो नमो लक्ष्मी जगत्पतेः पं फं बं भं पातो जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातो जङ्घे ह्रसौ लक्ष्मी गदाधरः सं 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 हं पातो गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत् लं छः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात् डं एं लं नां मं मे पातो लक्ष्मी सह सकलं वभो इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो यमो मां दक्षिणे पातो नैऋत्यां निरतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत् उत्तरे धनदः पाया दैशान्यामीश्वरो वतो वज्रशक्ति दण्डखड्गा
यष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च माम् दशदिच्छो सदा पातो लक्ष्मीनारायणः प्रभो प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः शङ्करशरणोर्धरात्रेभ्यात् प्रभातेभ्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वकसेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्रसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो ॐ ॐ ॐ रणराजा चौररिपुधः पायश्च मां केशवः ह्रीं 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 ह्रा ह्रा ह्रसौः हसहसौः वह्नेर्वातान् माधवः ह्रीं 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 जलपर्वताग्निभयदः पायादनन्तो विभो श्रीं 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 सा साललं प्रतिदिनं लक्ष्मीधवा पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः पराचीन पदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः गन्धाष्टकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत् धारयेद् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासो कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा चयाङ्गना सा वन्देयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपाम् वर्णलक्षा पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोका पितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्चावलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्ते स्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः अथ विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे अथ कवचम् ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णुः समन्ततः रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदर
लम्बोदरः प्रभो श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः नारायण बाहु मे पातु लक्ष्मी गदाग्रधः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो टं ठं डं ढं कटिं पातु नारायणनायकः तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतेः पं फं बं भं पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्रसौ लक्ष्मी गदाधरः सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत् लं छः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् डं एं लं नां मं मे पातु लक्ष्मी सहसकलं वभो इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत् उत्तरे धनदः पाया दैशान्यामीश्वरोऽवतु वज्रशक्ति दण्डखड्गा पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च मां दशदिक्षो सदा पातु लक्ष्मीनारायणः प्रभो प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः शङ्करशरणोर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वकसेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजा चौररिपुधः पायश्च मां केशवः ह्रीं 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 ह्रा ह्रा ह्रसौः हसहसौः वह्नेर्वातान् माधवः ह्रीं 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 जलपर्वताग्नि भयदः पायादनन्तो विभो श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मी धवा पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः पराचीन पदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः गन्धाष्टकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत् धारयेत् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा चयाङ्गना सा वन्देयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपाम् वर्णलक्षा पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात्
अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोका पितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तेस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः अथ विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानं पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे अथ कवचम् ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णुः समन्ततः ह्रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभो श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातो देवो लक्ष्मी जनार्दनः नारायणा बाहु मे पातो लक्ष्मी गदाग्रधः नमः पार्श्वौ सदा पातो लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातो वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातो कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः ह्रीं ह्रीं ऐं ऐं पातो पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातो नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातो श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातो कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो टं ठं डं ढं कटिं पातो नारायणनायकः तं थं दं धं पातो चोरो नमो लक्ष्मी जगत्पतेः पं फं बं भं पातो जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातो जङ्घे ह्रसौ लक्ष्मी गदाधरः सं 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 हं पादो गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत् लं छः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात् डं एं लं नां मं मे पातो लक्ष्मी सहसकलं वभो इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो यमो मां दक्षिणे पातो नैऋत्यां निरतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत् उत्तरे धनदः पाया दैशान्यामीश्वरोऽवतो वज्रशक्ति दण्डखड्गा पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च मां दशदिक्षो सदा पातो लक्ष्मीनारायणः प्रभो प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः शङ्करशरणोर्धरात्रेभ्यात् प्रभातेभ्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वकसेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो ॐ रणराजा चौररिपुधः पायश्च मां केशवः ह्रीं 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 ह्रसौः हसहसौः वह्नेर्वातान् माधवः ह्रीं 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 जलपर्वताग्नि भयदः पायादनन्तो विभो श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मी धवा पातु मां
इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः पराचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः गन्धाष्टकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत् धारयेद् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासो कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा चयाङ्गना सा वन्देयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपाम् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोकापितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्चावलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्ते स्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः अथ विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानं पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे अथ कवचम् ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णुः समन्ततः रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभो श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातो देवो लक्ष्मी जनार्दनः नारायणा बाहुमे पातो लक्ष्मी गदाग्रधः नमः पार्श्वौ सदा पातो लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातो वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातो कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः ह्रीं ह्रीं ऐं ऐं पातो पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातो नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातो श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातो कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो टं ठं डं ढं कटिं पातो नारायणनायकः तं थं दं धं पातो चोरो
चोरो नमो लक्ष्मी जगत्पतेः पं फां बं भां पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रां लं वं पातु जङ्घे ह्सौ लक्ष्मी गदाधरः सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत् लं छः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् डं ऐं लं नां मं मे पातु लक्ष्मी सह सकलं वपो इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत् उत्तरे धनदः पाया दैशान्यामीश्वरोऽवतु वज्रशक्ति दण्डखड्गा पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च मां दशदिच्छो सदा पातो लक्ष्मीनारायणः प्रभो प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः शङ्करशरणोर्धरात्रेभ्यात् प्रभातेभ्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वकसेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजा चौररिपुधः पायश्च मां केशवः ह्रीं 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 ह्रा ह्रा ह्सौः हसौः वह्नेर्वातान् माधवः ह्रीं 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 जलपर्वताग्नि भयदः पायादनन्तो विभो श्रीं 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 सा सा साललं प्रतिदिनं लक्ष्मी धवा पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः पराचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः गन्धाष्टकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत् धारेत् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा चयाङ्गना सा वन्देयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपाम् वर्णलक्षा पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात् गोपनीयं स्वयोनिवात् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोकापितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्चावलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमा
रमाबीजं पराशक्तेस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। अथ विनियोगः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्यास्य वर्षिः इत्युपछन्दः। श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः। ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णुसमन्ततः। रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभो। श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः। लक्ष्मी कण्ठं सदा पातो देवो लक्ष्मी जनार्दनः। नारायणा बाहुमे पातो लक्ष्मी गदाग्रधः। नमः पार्श्वौ सदा पातो लक्ष्मी नन्दैकनन्दनः। अं आं इं ऐं पातो वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ह्रीं ह्रीं पातो कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः। ह्रीं ह्रीं ऐं ऐं पातो पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः। ॐ औं अं अः पातो नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातो श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातो कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो। टं ठं डं ढं कटिं पातो नारायणनायकः। तं थं दं धं पातो चोरो नमो लक्ष्मी जगत्पतेः। पं फं बं भं पातो जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातो जङ्घे ह्रसौ लक्ष्मी गदाधरः। सं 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 हं पातो गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत्। लं छः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात्। डं एं लं नां मं मे पातो लक्ष्मी सहसकलं वभो। इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो। यमो मां दक्षिणे पातो नैऋत्यां निरतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत्। उत्तरे धनदः पायादैशान्यामीश्वरोऽवतो। वज्रशक्ति दण्डखड्गा पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः। अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च मां। दशदिक्षो सदा पातो लक्ष्मीनारायणः प्रभो। प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादो नरसिंहकः। शङ्करशृणोर्धरात्रेभ्यात् प्रभातेभ्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्युते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्रसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो। ॐ रणराजा चौररिपुधः पायश्च मां केशवः। ह्रीं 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 ह्रसौ हसहसौ वह्नेर्वातान् माधवः। ह्रीं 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 जलपर्वताग्नि भयदः पायादनन्तो विभो। श्रीं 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 सा साललं प्रतिदिनं लक्ष्मी धवा पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। पराचीन पदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः। गन्धाष्टिकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत्।
धारयेद् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासो कल्याणे गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा चयाङ्गना सा वन्देयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपाम् वर्णलक्षा पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवा प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मलोका पितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवाल्लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरस्यति दानवान् जघान् रावणादिश्च किं वच्चेऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तेस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः अथ विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानं पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्यासितं चतुर्बाहुं लक्ष्मीनारायणं भजे अथ कवचम् ॐ वासुदेवावतो मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातो लक्ष्मी विष्णुः समन्ततः रसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभो श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातो देवो लक्ष्मी जनार्दनः नारायणा बाहु मे पातो लक्ष्मी गदाग्रधः नमः पार्श्वौ सदा पातो लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातो वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ह्रीं ह्रीं पातो कुक्षिं ह्रीं लक्ष्मी गरुणध्वजः ह्रीं ह्रीं ऐं ऐं पातो पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातो नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातो श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातो कृष्णं लक्ष्मी लक्ष्मीश्वरः प्रभो टं ठं डं ढं कटिं पातो नारायणनायकः तं थं दं धं पातो चोरो नमो लक्ष्मी जगत्पतेः पं फं बं भं पातो जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातो जङ्घे ह्रसौ लक्ष्मी गदाधरः सं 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 हं पादो गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्ग्रभृत् लं छः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात् डं एं लं नां मं मे पातो लक्ष्मी सहसकलं वभो इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो यमो मां दक्षिणे पातो नैऋत्यां निरतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरोत् उत्तरे धनदः पाया दैशान्यामीश्वरोऽवतो वज्रशक्ति दण्डखड्गा
सयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः अनन्तः पार्थदो नित्या मूर्धे ब्रह्मावताच्च माम् दशदिच्छो सदा पातो लक्ष्मीनारायणः प्रभो प्रभात पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः शङ्करश्रणोर्धरात्रेभ्यात् प्रभातेभ्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वकसेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो ॐ ॐ ॐ रणराजा चौररिपुधः पायश्च मां केशवः ह्रीं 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 ह्रा ह्रा ह्सौः हसौः वह्नेर्वातान् माधवः ह्रीं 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 जलपर्वताग्निभयदः पायादनन्तो विभो श्रीं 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 सा साललं प्रतिदिनं लक्ष्मीधवा पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणेष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदां लक्ष्मी सौवननं तत्त्वं परमार्थरसायनां मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्यात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधे त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोद्दितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः पराचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णां लभेद मोक्षं स साधकः गन्धाष्टकेन विलेख्ये द्रवौ भोज्ये जपनमनो पीतसूत्रेण संवेष्ट्या सौवर्णेनाथ वेष्टेत् धारयेद् घुटिकां मूर्धि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासो कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा चयाङ्गना सा वन्देयानकण्ठदेशे लभेत पुत्राश्चिरायुषः गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपाम् वर्णलक्षा पुरश्चर्या फलमाप्नोति साधकः बहूनोक्तेन किं देवे कवचस्यास्य पार्वती विनानेन न सिद्धे स्यान्मन्त्रस्यास्य महेश्वरे सर्वागं रहस्याढ्यं तत्त्वात् दत्तं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेनापदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवे लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमा गोपनीयं स्वयोनिवात् इति श्रीलक्ष्मीनारायणकवचम् ॐ श्री इदं विष्णवे नमः ॐ श्री इदं महालक्ष्मै नमः ॐ इदं लक्ष्मीनारायणाभ्यां नमो नमः।